याम्ये सदङ्गे नगरे रम्ये विभूषिताङ्गम् विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदम् ईशमेकम् श्रीनागनाथम् शरणम् प्रपद्ये श्रीनागनाथम् शरणम् प्रपद्ये याम्ये सदङ्गे नगरे रम्ये विभूषिताङ्गम् विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदम् ईशमेकम् श्रीनागनाथम् शरणम् प्रपद्ये श्रीनागनाथम् शरणम् प्रपद्ये याम्ये सदङ्गे नगरे रम्ये विभूषिताङ्गम् विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदम् ईशमेकम् श्रीनागनाथम् शरणम् प्रपद्ये श्रीनागनाथम् शरणम् प्रपद्ये याम्ये सदङ्गे नगरे रम्ये विभूषिताङ्गम् विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदम् ईशमेकम् श्रीनागनाथम् शरणम् प्रपद्ये श्रीनागनाथम् शरणम् प्रपद्ये।